दशमस्कन्धः अथ सप्तविंशोऽध्यायः 27th chapter. श्रीशुक उवाच गोवर्धने धृते शैल आसाराद्रक्षिते व्रजे गोलोकाद् आव्रजत् कृष्णम् सुरभिः शक्र एव च श्रीशुक उवाच गोवर्धने धृते शैल आसाराद्रक्षिते व्रजे गोलोकाद् आव्रजत् कृष्णम् सुरभिः शक्र एव च विविक्त उपसंगम्य पीडितः कृतहेलनः स्पर्शपादयोरेणम् किरीटेन अर्कवर्चसा उपसंगम्य प्रीडितः कृतहेलनः स्पर्शपादयोरेणम् किरीटेन अर्कवर्चसा दृष्टश्रुतानुभावोऽस्य कृष्णस्य अमिततेजसः नष्टत्रिलोकेशमदः इन्द्र आह कृताञ्जलिः इन्द्र उवाच शुद्धसत्त्वं तव धाम शान्तम् तपोमयं त्वस्तरजस्तमस्कम् मायामयोऽयं गुणसम्प्रवाहः न विद्यते ते अग्रहणानुबन्धः इन्द्र उवाच विशुद्धसत्त्वं तव धाम शान्तम् तपोमयं त्वस्तरजस्तमस्कम् मायामयोऽयं गुणसम्प्रवाहः न विद्यते ते अग्रहणानुबन्धः कुतो नु तद्धेतव ईशतकृता लोभादयो ये अबुधलिङ्गभावाः तथापि दण्डं भगवान् बिभर्ति धर्मस्य गुप्ते खल निग्रहाय धर्मस्य गुप्ते खल
कृता लोभादयो ये अबुधलिङ्गभावाः तथापि दण्डं भगवान् बिभर्ति धर्मस्य गुप्ते खलनिग्रहाय पिता गुरुस्त्वं जगतामधीशः पिता गुरुस्त्वं जगतामधीशः पिता गुरुस्त्वं जगतामधीशः दुरत्ययः काल उपातदण्डः दुरत्ययः काल उपातदण्डः दुरत्ययः काल उपातदण्डः हिताय स्वेच्छातनुभिः समीहत्से हिताय स्वेच्छातनुभिः समीहसे हिताय स्वेच्छातनुभिः समीहसे मानं विदुन्वन् जगदीशमानिना मानं विधन्वन् जगदीशमानिना मानं विधन्वन् जगदीशमानिना पिता गुरुस्त्वं जगदामधीशः दुरत्ययः काल उपात्तदण्डः हिताय स्वेच्छातनुभिः समीहसे मानं विधन्वन् जगदीशमानिनाम् ये मद्विधाज्ञा जगदीशमानिनः ये मद्विधाज्ञा जगदीशमानिनः ये मद्विधाज्ञा जगदीशमानिनः त्वां वीक्ष्य काले अभयमाशु तन्मदम् त्वां वीक्ष्य काले अभयमाशु तन्मदम् त्वां वीक्ष्य काले अभयमाशु तन्मदम् इत्वार्यमार्गं प्रभजन्त्यपस्मया इत्वार्यमार्गं प्रभजन्त्यपस्मया इत्वार्यमार्गं प्रभजन्त्यपस्मया येहा खलानाम् अपि तेऽनुशासनम् ईशा खलानामपि तेऽनुशासनम् ईशा खलानामपि तेऽनुशासनम् हे मद्विधाज्ञा जगदीशमानिनः त्वां वीक्ष्य काले अभयमाशु तन्मदम् हित्वार्यमार्गं प्रभजन्त्यपस्मया ईहा खलानामपि तेऽनुशासनम् सत्वं ममैश्वर्यमदप्लुतस्य सत्त्वं ममैश्वर्यमदप्लुतस्य सत्त्वं ममैश्वर्यमदप्लुतस्य कृतागसस्ते अविदुषः प्रभावम् कृतागसस्ते अविदुषः प्रभावम् कृतागसस्ते अविदुषः प्रभावम् गन्तुं प्रभोतार्हसि मूढचेतसः क्षन्तुं प्रभोचार्हसि मूढचेतसः क्षन्तुं प्रभोचार्हसि मूढचेतसः मैवं पुनर्भूत्मतिरीश मे असति एवं पुनर्भोन्मतिरेश मे असति मैवं पुनर्भोन्मतिरेश मे असति सत्तं ममैश्वर्यमदप्लुतस्य कृतागसस्ते अविदुषः प्रभावम् क्षन्तुं प्रभोचार्हसि मूढचेतसः मैवं पुनर्भोन्मतिरेश मे असति तवावतारोऽयमधोक्षज इह स्वयंभराणामुरुभारजन्मना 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 चमूपतीनाम् अभवाय देव समोपतीनामभवाय देव समोपतीनामभवाय देव भवाय युष्मच्चरणानुवर्तिनाम् भवाय युष्मच्चरणानुवर्तिनाम् भवाय युष्मच्चरणानुवर्तिनाम् तवावतारोऽयमधोक्षजैः स्वयंभराणामुरुभारजन्मना चमूपतीनामभवाय देव भवाय युष्मच्चरणानुवर्तिनाम्
नमस्तुभ्यं भगवते नमस्तुभ्यं भगवते नमस्तुभ्यं भगवते पुरुषाय महात्मने पुरुषाय महात्मने पुरुषाय महात्मने वासुदेवाय कृष्णाय वासुदेवाय कृष्णाय वासुदेवाय कृष्णाय सात्वतां पतये नमः सात्वतां पतये नमः सात्वतां पतये नमः नमस्तुभ्यं भगवते पुरुषाय महात्मने वासुदेवाय कृष्णाय सात्वतां पतये नमः स्वच्छन्दोपातदेहाय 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 विशुद्धज्ञानमूर्तये शुद्धज्ञानमूर्तये विशुद्धज्ञानमूर्तये सर्वस्मै सर्वबीजाय सर्वस्मै सर्वबीजाय सर्वस्मै सर्वबीजाय सर्वभूतात्मने नमः सर्वभूतात्मने नमः सर्वभूतात्मने नमः स्वच्छन्दोपात्तदेहाय विशुद्धज्ञानमूर्तये सर्वस्मै सर्वबीजाय सर्वभूतात्मने नमः मयेदं भगवन् गोष्ठ मयेदं भगवन् गोष्ठा मयेदं भगवन् गोष्ठा नाशाय असारवायुभिः नाशाय असारवायुभिः नाशाय असारवायुभिः चेष्टितं विहते यज्ञे चेष्टितं विहते यज्ञे चेष्टितं विहते यज्ञे मानिना तीव्रमन्युना मानिना तीव्रमन्युना मानिना तीव्रमन्युना मयेदं भगवन् गोष्ठा नाशाय असारवायुभिः चेष्टितं विहते यज्ञे मानिना तीव्रमन्युना त्वयेषानुगृहीतोऽस्मि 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 त्वस्तस्तम्भो वृतोऽध्यमः ध्वस्तस्तम्भोऽवृथाद्यमः ध्वस्तस्तम्भोऽवृथाद्यमः ईश्वरं गुरुम् आत्मानम् ईश्वरं गुरुम् आत्मानम् ईश्वरं गुरुम् आत्मानम् त्वाम् अहं शरणं गतः त्वाम् अहं शरणं गतः त्वाम् अहं शरणं गतः त्वयेषानुगृहीतोऽस्मि ध्वस्तस्तम्भोऽवृथाद्यमः ईश्वरं गुरुम् आत्मानम् त्वमहं शरणं गतः श्रीशुक उवाच श्रीशुक उवाच श्रीशुक उवाच एवं सङ्कीर्तितः कृष्णः एवं सङ्कीर्तितः कृष्णः एवं सङ्कीर्तितः कृष्णः मघो न भगवानमुम् मघोना भगवानमुम् मघोना भगवानमुम् मेघगम्भीरया वाचा मेघगम्भीरया वाचा मेघगम्भीरया वाचा रहसन्निदमब्रवीत् प्रहसन्निदमब्रवीत् प्रहसन्निदमब्रवीत् श्रीशुक उवाच एवं सङ्कीर्तितः कृष्णः मघोना भगवानमुम् मेघगम्भीरया वाचा प्रहसन्निदमब्रवीत् श्रीभगवानुवाच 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 मया ते कार्यमघवन्
मखभङ्गोऽनुगृह्णता मदनुस्मृतये नित्यम् मत्तस्य इन्द्रश्रिया भृशम् श्रीभगवानुवाच मया ते कालिमघवन्न मुखभङ्गोऽनुगृह्णता मदनुस्मृतये नित्यम् मत्तस्य इन्द्रश्रिया भृशम् मामैश्वर्य श्रीमदन्धः दण्डपाणिं न पश्यति सम्भ्रंशयामि सम्पद्भ्यः यस्य च इच्छाम्यनुग्रहम् मामैश्वर्यै श्रीमदान्धः दण्डपाणिं न पश्यति सम्भ्रंशयामि सम्पद्भ्यः यस्य च इच्छाम्यनुग्रहम् क्षम्यतां शक्रभद्रं वः क्रियतां मे अनुशासनम् हीयतां स्वाधिकारेषु युक्तैर्वस्तम्भवर्जितैः गम्यतां चक्रभद्रं वः क्रियतां मे अनुशासनम् स्थीयतां स्वाधिकारेषु युक्तैर्वस्तम्भवर्जितैः अथाह सुरभिकृष्टम् अभिवन्द्य मनस्विनी स्वसन्तानैरुपामन्त्र्य उपरूपिणमीश्वरम् अथाह सुरभिकृष्णम् अभिवन्द्य मनस्विनी स्वसन्तानैरुपामन्त्र्य उपरूपिणमीश्वरम् सुरभिरुवाच कृष्ण कृष्ण महायोगिन् विश्वात्मन् विश्वसम्भव भवता लोकनाथेन सनाथा वयमच्युत कृष्ण कृष्ण महायोगिन् विश्वात्मन् विश्वसम्भव भवता लोकनाथेन सनाथा वयमच्युता त्वं नः परमकं दैवम् त्वं न इन्द्रो जगत्पते भवाय भवगो विप्र देवानां ये च साधवः देवानां ये च साधवः
नहात्वा अभिषेक्ष्यामः इन्द्रं नहात्वाभिषेक्ष्यामः इन्द्रं नहात्वाभिषेक्ष्यामः ब्रह्मणा नोदिता वयम् ब्रह्मणा नोदिता वयम् ब्रह्मणा नोदिता वयम् अवतीर्णोऽसि विश्वात्मन् अवतीर्णोऽसि विश्वात्मन् अवतीर्णोऽसि विश्वात्मन् भूमेः भारापनुत्तये भूमेः भारापनुत्तये भूमेः भारापनुत्तये इन्द्रं नहात्वाभिषेक्ष्यामः ब्रह्मणा नोदिता वयम् अवतीर्णोऽसि विश्वात्मन् भूमेः भारापनुत्तये श्रीशुक उवाच श्रीशुक उवाच श्रीशुक उवाच एवं कृष्णमुपामन्त्र्य एवं कृष्णमुपामन्त्र्य सुरभिः पयसात्मनः सुरभिर्पयसात्मनः जलैः आकाशगङ्गाया जलैः आकाशगङ्गाया ऐरावतकरोद्धृतैः ऐरावतकरोद्धृतैः श्रीशुक उवाच एवं कृष्णमुपामन्त्र्य सुरभिर्पयसात्मनः जलैः आकाशगङ्गाया ऐरावतकरोद्धृतैः इन्द्रः सुरर्षिभिः साकम् इन्द्रस्तुरर्षिभिः साकम् मोदितो देवमातृभिः नोदितो देवमातृभिः अभ्यसिञ्चत दाशार्हम् अभ्यसिञ्चत दाशार्हम् गोविन्द इति चाभ्यदात् गोविन्द इति चाभ्यधात् इन्द्रस्तुरर्षिभिः साकम् नोदितो देवमातृभिः अभ्यसिञ्चत दाशार्हम् गोविन्द इति चाभ्यधात् सर्वत्र गोविन्द नाम संकीर्तनम् गोविन्दनाम संकीर्तनम् गोविन्द तत्रागदास्तुम्बुरु नारदादयो तत्रागतास्तुम्बुरुनारदादयो गन्धर्व विद्याधर सिद्धचारणाः गन्धर्वविद्याधरसिद्धचारणाः जगुर्यशो लोकमलापहं हरेः जगुर्यशो लोकमलापहं हरेः जगुर्यशो लोकमलापहं हरेः सुराङ्गना सन्ननृतुल्मुदान्विताः तत्रागतास्तुम्बुरुनारदादयो गन्धर्वविद्याधरसिद्धचारणाः जगुर्यशो लोकमलापहं हरेः सुराङ्गनाः संनृतुर्मुदान्विताः सन्तुष्टु गुरुदेवनिकायकेतवः संतुष्टुर्देवनिकायकेतवः संतुष्टुर्देवनिकायकेतवः यवाकिरंश्च अद्भुतपुष्पवृष्टिभिः यवाकिरंश्च अद्भुतपुष्पवृष्टिभिः यवाकिरंश्च अद्भुतपुष्पवृष्टिभिः लोकापरा निर्वृतिमाप्नुवं स्त्रयः लोकापरानिर्वृतिमाप्नुवंस्त्रयः लोकापरानिर्वृतिमाप्नुवंस्त्रयः गावस्तदागामनयन् पयोधृता
गावस्तदा कामनयन् वयोधृता गावस्तदा कामनयन् वयोधृता तं दट्टवर्देव निकायने तमः देवाकिनं च अद्भुतपुष्पवृष्टिभिः लोकाः परां निर्वृतिमाप्तुवं श्रयः गावस्तदा कामनयन् वयोधृताम् नानारसौघासरितः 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 वृक्षा आसन् मधुश्रवाः वृक्षा आसन् मधुस्रवाः वृक्षा आसन् मधुस्रवाः अकृष्टपच्यौषधयः अकृष्टपच्योषधयः अकृष्टपच्योषधयः गिरयो बिभ्रदुद्मनीन् गिरयो बिभ्रदुन्मनीन् गिरयो बिभ्रदुन्मनीन् नानारसौघासरितः वृक्षा आसन् मधुस्रवाः अकृष्टपच्योषधयः गिरयो बिभ्रदुन्मनीन् कृष्णे अभिषिक्त एतानि कृष्णे अभिषिक्तरेतानि कृष्णे अभिषिक्तरेतानि तत्त्वानि कुरु नन्दन सत्त्वानि कुरु नन्दन सत्त्वानि कुरु नन्दन निर्वैराण्यभवन्तात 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 घोराण्यपि निसर्गतः क्रूराण्यपि निसर्गतः क्रूराण्यपि निसर्गतः कृष्णे अभिषिक्तरेतानि सत्त्वानि कुरु नन्दन निर्वैराण्यभवन्तात क्रूराण्यपि निसर्गतः इति गोकुलपतिम् इति गोकुलपतिम् गोविन्दम् अभिषिच्य सः गोविन्दम् अभिषिच्य सः गोविन्दम् अभिषिच्य सः अनुज्ञातो ययो शक्रः अनुज्ञातो ययो शक्रः अनुज्ञातो ययो शक्रः ऋतो देवादिभिर्दिवम् देवादिभिर्दिवम् ऋतो देवादिभिर्दिवम् इति गोकुलपतिम् गोविन्दम् अभिषिच्य सः अनुज्ञातो ययो शक्रः ऋतो देवादिभिर्दिवम् इति श्रीमद्भागवते महापुराणे इति श्रीमद्भागवते महापुराणे इति श्रीमद्भागवते महापुराणे पारमहंस्यां संहितायां दशमस्कन्धे पारमहंस्यां संहितायां दशमस्कन्धे पारमहंस्यां संहितायां दशमस्कन्धे पूर्वार्धे इन्द्रस्तुतिर्नाम सप्तविंशोऽध्यायः पूर्वा